Subscribe. विष भीतिं स दर्हाति व्याधिश्च नाशयतु मे जगतातमीशः। दुस्साह दुर्यशसि क्रुद्धं विषं भयं क्रोधं च व्याधि शासनातु मे विश्वातमीशः। अस्मिन् वीडियो मध्ये उल्लेखिताः उपायाः लाभाः परामर्शाः कथनानि च केवलं सामान्यसूचनार्थम् एव सन्ति। एतत् वीडियो अन्तिम सत्यं न मन्यताम् अथवा दावान् न कुर्वन्तु तथा च स्वविवेकस्य उपयोगं कुर्वन्तु। धन्यवादः। शुभं भवतु।